सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते नारायणी नमोस्तुते नारायणी नमोस्तुते। जगत्पूज्ये जगद्वंदे सर्वशक्ति स्वरूपिणी पूजां ग्रहाण कामारी जगन्मातेर्नमोस्तुते। शैलपुत्रे नमः। त्रिपुरां त्रिगुणाधारां मार्गज्ञानस्वरूपिणीं त्रैलोक्यवन्दितां देवीं त्रिमूर्तिं पूजयाम्यहं। ब्रह्मचारिणीं नमः। कालिकां तु कालातीतां कल्याणहृदयां शिवां कल्याणजननीं नित्यं कल्याणीं पूजयाम्यहं। चन्द्रघण्टायै नमः। अणिमादिगुणोद्वारा मकराकारचक्षुषां अनन्तशक्ति वेदान्तां कामाक्षीं पूजयाम्यहं। कूष्माण्डयै नमः। चण्डवीरां चण्डमायां चण्डमुण्डप्रभुञ्जनीं तां नमामि च देवेशीं चण्डिकां पूजयाम्यहं। स्कन्दमात्रे नमः। सुखानन्दकरां शान्तां सर्वदेव नमस्कृतां सर्वभूतात्मिकां देवीं शाम्भवीं पूजयाम्यहं। कात्यायन्यै नमः। चण्डवीरां चण्डमायां चण्डमुण्डप्रभुञ्जनीं तां नमामि च देवेशीं गायत्रीं पूजयाम्यहं। कालरात्रे नमः। सुन्दरीं स्वर्णवर्णाङ्गीं सुखसौभाग्यदायिनीं सन्तोषजननीं देवीं सुभद्रां पूजयाम्यहं। महागौर्यै नमः। दुर्गमे दुस्तरे कार्ये भयदुर्गविनाशिनीं पूजयामि सदा भक्ता दुर्गा दुर्गतिहारिणीं। सिद्धदात्रे नमः।